मम प्रियाः देशवासिनः नमस्कारः। अद्य डिसेम्बर् मासस्य 27 दिवसः। दिवसचतुष्टयानन्तरम् एव एकविंशोत्तरद्विसहस्रतमं वर्षम् आरब्धा। अद्यतनं मनोगतम् एकप्रकारेण 2020 वर्षस्य अन्तिमं प्रसारणम्। आगामि मनोगतम् एकविंशोत्तरद्विसहस्रतमे वर्षे आरब्धा। सखायः, मम पुरतः भवद्भिः लिखितानि बहूनि पत्राणि सन्ति। माइगोव इत्यत्र भवन्तः यान् परामर्शान् प्रेषयन्ति तान्यपि मम समक्षं वर्तन्ते। बहवो जनाः दूरभाषेण स्वीयं वृत्तं ज्ञापितवन्तः। एतेषु अधिसंख्य सन्देशेषु विगतवर्षस्य अनुभवाः, एकविंशोत्तरद्विसहस्रतम वर्ष सम्बद्धाः सङ्कल्पाः च सन्ति। कोल्हापुरतः अंजलि महोदया अलिखत् यत् नूतन वर्षारंभे वयम् अन्यान् वर्धापयामः, तेभ्यः ताभ्यश्च शुभकामनाः प्रयच्छामः, तर्हि क्रमेऽस्मिन् वयं नवीनमेकं कार्यं करवाम। कथं न वयं निजदेशं वर्धापयाम, देशाय अपि शुभकामनाः वदाम। अंजलि महोदये, वस्तुतस्तु उत्तमोऽयं विचारः। अस्मदीयोऽयं देशः एकविंशोत्तरद्विसहस्रतमे वर्षे सफलतानां नूतन शिखराणि संस्पृशेत्। जगति भारतस्य अभिज्ञानम् इतः परमपि दृढतरं स्याद् इति कामनातः बृहत्तरं किं भवितुं शक्नोति। सखायः, नमो ऐप् इत्यत्र मुम्बय्याः अभिषेक महोदयः सन्देशमेकं प्रेषितवान्। सः अलिखत् यत् 2020 वर्षेण यत् दर्शितं, यत् शिक्षितं तन्न कदाचित् विचारितमपि आसीत्। कोरोना सम्बद्धानि सर्वाण्यपि वृत्तानि तेन लिखितानि सन्ति। एतेषु पत्रेषु सन्देशेषु च अन्यतमं वृत्तं यद्धिमां सर्वसामान्यं विशिष्टं च प्रतीयते तदहम् अद्य भवद्भिः संविभाजयितुं वाञ्छामि। अधिकतमेषु पत्रेषु जनाः देशस्य सामर्थ्यं, देशवासिनां च सामूहिक शक्तिं सुबहु प्रशंसितवन्तः। यदा जनता संचार रोध सदृशः अभिनव प्रयोगः अशेष विश्वस्य कृते प्रेरणास्पदं सञ्जातः, यदा करताडनं स्थालिवादनं च कृत्वा देशः कोरोना योद्धॄन् सम्मानितवान्, एकतां च प्रादर्शयत्, तदपि अनेके जनाः स्मृतवन्तः। सखायः, देशस्य सामान्यतमः मानवः अपि परिवर्तनमिदम् अन्वभवत्। अहं देशे आशायाः अद्भुतमेकं प्रवाहमपि अपश्यम्। समाह्वानानि तु अनेकानि आगतानि, संकटानि च अनेकानि उपास्थितानि। कोरोना कारणात् जगति आपूर्ति श्रृंखलापि अनेकविधा बाधिता, परं च वयं प्रत्येकमपि संकटात् नवं शिक्षणम् आदत्तवन्तः। देशे नवीनं सामर्थ्यमपि समुद्भूतम्। यदि शब्दैः कथनीयमस्ति चेत् अस्य सामर्थ्यस्य नामास्ति आत्मनिर्भरता। सखायः, दिल्लीवासिना अभिनव बैनर्जी महोदयेन स्वीयः यः अनुभवः लिखित्वा मह्यं प्रेषितः सः अपि अतितरां रोचकः अस्ति। अभिनव महोदयेन स्वीयज्ञातिजनानां बालकेभ्यः उपहारप्रदानार्थं कानिचन क्रीडनकानि क्रयणीयानि आसन्, अतः सः दिल्ल्याः झण्डेवालान् विपणिम् अगच्छत्। भवत्सु अनेके अवगताः स्युः, दिल्ल्याम् एषा विपणि द्विचक्रिकानां क्रीडनकानां च कृते विख्याता अस्ति। पूर्वं तत्र महार्घ क्रीडनकानां तात्पर्यमपि आसीत् आयातितानि क्रीडनकानि, तथा च अल्पार्घाणि क्रीडनकानि अपि बहिस्तः आगच्छन्ति स्म। परं च अभिनव महाशयः पत्रेऽस्मिन् अलिखत् यत् साम्प्रतम् अत्रत्याः अनेके आपणिकाः उपभोक्तॄन् वारं वारम् एवम् उक्त्वा क्रीडनकानि विक्रीणन्ति यत् बाढम् इदं क्रीडनकं, यतोहि एतत् भारते विनिर्मितं मेड इन इंडिया अस्ति। उपभोक्तारः अपि भारते विनिर्मितानि क्रीडनकानि एव अभियाचन्ते। इदमेवास्ति एतद्धि विचारधारायां कियत् प्रकारकं महत् परिवर्तनं विद्यते। इदमस्ति साक्षात् जीवत् साक्ष्यम्। देशवासिनां विचारेषु कियत् बृहत् परिवर्तनम् आयाति तच्चापि एकस्य वर्षस्य आभ्यन्तरे एव। अस्य परिवर्तनस्य अंकनं सरलं नास्ति।
अर्थशास्त्रिणोऽपि इदं निजमानकाधारेण तोलयितुं नैव शक्नुवन्ति। सखायः विशाखापत्तनतः वेंकट मुरली प्रसाद महोदयः मह्यं पत्रं प्रेषितवान्। तस्मिन् यत् लिखितं तदपि नूतनम् एव। वेंकट महोदयः अलिखत्, अहं भवते विंशत्यै एकविंशत्यै अर्थात् एकविंशत्यधिक-द्विसहस्रतमाय ईस्वीय वर्षाय स्वकीयम् ABC इति प्रेषयामि। अहं न किमपि अवगतवान् यत् ABC इत्यनेन कः अभिप्रायः। तदा संलग्नकम् अपश्यम्। तेन ज्ञातं यत् ABC इत्यनेन अभिप्रायः अस्ति आत्मनिर्भर भारत चार्ट इति। रोचकमिदम् अवर्तत। वेंकट महोदयेन प्रतिदिनं प्रयोग वस्तूनां सूचिः विनिर्मिता। एतस्याम् आणविक शिक्षण सामग्री, सेल्फ केयर इत्यादीनि अन्यानि च वस्तूनि सम्मिलितानि सन्ति। वेंकटवर्यः अकथयत् यत् ज्ञातावस्थायां वयं तेषां विदेश निर्मितानाम् उत्पादानां प्रयोगं कुर्मः येषां विकल्पाः सहजतया भारते उपलब्धाः सन्ति। इदानीम् असौ शपथं स्वीकृतवान्, केवलं तेषाम् उत्पादानां प्रयोगं करिष्यामि येषां निर्माणे भारतवासिनां श्रमः स्यात्। सखायः सहैव अनेन एतादृशं लिखितं यन्मह्यम् अरोचत। असौ अलेखीत्, वयम् आत्मनिर्भर भारतं समर्थयामः, परम् एतेन सह भारतीयेभ्यः उत्पादकेभ्यः अपि स्पष्टः सन्देशः भवेत् यत् तेषाम् उत्पादानां गुणवत्ता विषये अवधानं सर्वथा स्यात्। विषयः तु उत्तमः, जीरो इफेक्ट जीरो डिफेक्ट इति विचारेण कार्यं कर्तुम् उचितः कालः एषः। अहं देशस्य समवायान् उत्पादक नेतृवृन्दानि च प्रार्थये देशवासिभिः सुदृढः पदक्षेपः सुचिन्तितः। प्रतिगृहं वोकल फॉर लोकल इत्यस्य ध्वनिः गुञ्जितः अस्ति। एषः समयः सुनिश्चितीकरणस्य समयः यद् अस्माकम् उत्पादाः विश्वस्तरीयाः भवन्तु। यत् विश्वप्रसिद्धं तद् भारते निर्मातुं यतामहे। एतदर्थम् उद्योगपतिभिः अग्रे आगन्तव्यम्। स्टार्टअप्स् इति नवप्रकल्पाः अग्रे आगच्छेयुः। पुनरेकवारम् अहं वेंकट महोदयस्य उत्तमान् प्रयासान् वर्धापयामि। अयि भो वयस्याः एषा भावना अस्माभिः चिरं स्थापनीया, रक्षणीया, वर्धनीया च। पूर्वमपि मया कथितं, पुनरपि देशवासिनां समक्षम् आग्रहं करोमि। भवन्तः अपि एकां सूचीं निर्मान्तु। प्रतिदिनं प्रयुक्तवस्तूनां विवेचनं कुर्वन्तु। किं वस्तु अनवधानेन विदेश निर्मितं प्रयुज्यते? अस्माकं जीवने विदेश निर्मित वस्तूनां समावेशः कियान् अस्ति? एक प्रकारेण तैः वस्तुभिः वयं दासीकृताः। एतेषां विकल्पाः अस्माभिः चिन्तनीयाः। एतदपि सुनिश्चितीकर्तव्यं यत् भारत निर्मितं वस्तु एव प्रयुञ्ज्महे। भवन्तः प्रतिवर्षं प्रतिज्ञां स्वीकुर्वन्ति। ऐषमः एका प्रतिज्ञा राष्ट्राय अपि अवश्यं भवतु। मम प्रियाः देशवासिनः, अस्माकं देशेन आततायिभ्यः अत्याचारिभ्यश्च देशस्य पुरातन संस्कृते संरक्षणाय नैकानि बलिदानानि प्रदत्तानि सन्ति। तानि स्मर्तुमपि अद्यतनं दिनम्। अद्यतने एव दिवसे गुरु गोविंद सिंह वर्यस्य पुत्रौ जोरावर सिंहः, फतेह सिंहः च जीवितावस्थायां भित्तौ पिहिति कृतौ आस्ताम्। अत्याचारिणः वाञ्छन्ति स्म यत् साहिबजादे इति युवराजाः स्वकीयाम् आस्थां त्यजेयुः, महद् गुरुपरम्परां च परित्यजेयुः। परमस्माकं वीर युवराजैः सत्यपि लघुवयसि अद्भुतः साहसः प्रदर्शितः, इच्छाशक्तिश्च प्रदर्शिता। आततायिनः तौ यदा भित्तौ पूरयन्तः आसन्, यथा यथा मृत्युः निकटम् आसीत् तथापि एतौ न भयभीतौ। अद्यतने एव दिवसे गुरु गोविंद सिंह वर्यस्य माता गुजरी इत्यनयापि प्राणाहुतिः प्रदत्ता आसीत्। प्रायशः एक सप्ताह पूर्वं गुरु गोविंद सिंह वर्यस्य अपि पुण्यतिथिः आसीत्। अहमत्र देहल्यां गुरुद्वारा रकाबगंज इत्यत्र गत्वा गुरु तेग बहादुर वर्यं प्रति श्रद्धा कुसुमाञ्जलि प्रदानस्य अवसरं प्राप्तवान्। अस्मिन्नेव मासे श्री गुरु गोविंद सिंह प्रेरिताः अनेके जनाः भूमौ शयनं कुर्वन्ति। जनाः गुरु गोविंद सिंहस्य परिवारेण प्रदत्तं बलिदानं भावपूर्णावस्थायां स्मरन्ति।
एषा आहुतिः सम्पूर्ण मानवतायै देशाय च शिक्षाम् अदात्। अनया हि अस्माकं सभ्यता सुरक्षिता। वयं सर्वेपि आहुत्याः अस्या ऋणिनः स्मः। पुनरेकवारम् अहं श्री गुरु तेग बहादुरं मातरं गुजरीं श्री गुरु गोविंद सिंहम् अथ च चतुर्भ्यः युवराजेभ्यः नमस्करोमि। तद्बलिदानं सादरं प्रणमामि। एतादृशैः बलिदानैः एव भारतस्य स्वरूपं संरक्षितमस्ति। मम प्रियाः देशवासिनः, इदानीम् एतादृशीम् एकां वार्तां श्रावयामि यां श्रुत्वा आनन्दः अपि आयास्यति, भवन्तः गर्वान्विताः च भविष्यन्ति। भारते लेपर्ड्स् इत्युक्ते चित्रकाणां संख्यायां 14,200 वर्षतः 18,200 वर्षं यावत् प्रतिशतं षष्टिमिता वृद्धिः संजाता अस्ति। 14,200 वर्षे चित्रकाणां संख्या प्रायशः 109,000 आसीत्। तत्रैव 19,200 वर्षे एषा 52,800 संवृत्ता। एते ते एव चित्रकाः सन्ति येषां विषये जिम् कॉर्बेट् वृन्दपक्षतः उक्तमासीत्, यैः चित्रकस्य प्रकृतौ स्वच्छन्द विचरणं न दृष्टं ते चित्रक सौन्दर्यस्य कल्पनाम् एव न कर्तुं शक्नुवन्ति। तस्य वर्णानां सौन्दर्यं चलन सौन्दर्यं च नैव ज्ञातुं समर्थाः भवन्ति। देशस्य अधिकेषु राज्येषु विशेषरूपेण मध्यभारते चित्रक संख्या एधिता अस्ति। चित्रक संख्यादृशा राज्येषु क्रमशः मध्यप्रदेशः, कर्णाटकं, महाराष्ट्रं च मूर्ध्नि सन्ति। एषा उत्कृष्टा उपलब्धिः। सम्पूर्णे विश्वे चित्रकाः संकटान् सम्मुखीकुर्वन्ति। विश्वे तेषाम् उत्पत्तिस्थानानि क्षतिग्रस्तानि जातानि। एतादृशे समये चित्रकाणां संख्या वृद्धिं कृत्वा भारतेन समग्राय विश्वाय मार्गः प्रदर्शितः। भवन्तः जानन्तः स्युः यद् विगतेषु कतिपयेषु वर्षेषु भारते सिंह संख्या वर्धिता अस्ति, व्याघ्र संख्या अपि वृद्धा अस्ति, सहैव वनक्षेत्रमपि वृद्धं जातम्। एतस्य कारणम् इदं न केवलं शासनम् अपितु बहवः जनाः, सामाजिक समूहाः, नैकाः संस्थाः चापि वृक्ष वन वन्य जीव संरक्षणार्थं प्रयत्नरताः वर्तन्ते। ते सर्वेपि धन्यवादार्हाः सन्ति। सखायः अहं तमिलनाडोः कोयम्बटूरे एकस्य हृदयस्पर्शिनः प्रयासस्य विषये अपठम्। भवन्तः अपि सञ्चारमाध्यमेषु इदं दृष्टवन्तः स्युः। लोकाय स्वचालिता सन्धिका अस्माभिः दृष्टा एव, परं कोयम्बटूरस्य गायत्री इति एकया पुत्र्या स्वपित्रा सह पीडिताय श्वानाय चलासन्धिका विनिर्मिता। एषां संवेदनशीलता प्रेरणादायिनी वर्तते। अथ इदं तदेव भवितुम् अर्हति यदा व्यक्तिः प्रतिजीवं दया कारुण्य भाव भरिता स्यात्। दिल्ल्यां राष्ट्रिय राजधानीवर्ति क्षेत्रेषु देशस्य अन्य नगरेषु च शैत्याधिक्यकाले मार्गस्थानां पशूनाम् अवधानार्थं बहवः प्रयत्नरताः सन्ति। ते पशूनां भोजनादारभ्य उष्ण वस्त्रशय्यादि वस्तूनां व्यवस्थां कल्पयन्ति। केचन तादृशाः अपि सन्ति ये प्रतिदिनं सहस्रेभ्यः पशुभ्यः भोजन व्यवस्थां कुर्वन्ति। एतादृशाः प्रयासाः निश्चयेन श्लाघनीयाः। एवं प्रकारकाः उत्तमाः प्रयासाः उत्तर प्रदेशस्य कौशाम्बी जनपदे अपि जायन्ते। तत्र कारावासे बन्दिनः पुरातनेभ्यः कम्बलेभ्यः आवरकाणि निर्मान्ति। एतानि कम्बलानि कौशाम्बी जनपद सहितम् अन्य जनपद कारावासेभ्यः गृह्यन्ते, ततः च सीवनं कृत्वा गोशालाभ्यः प्रेष्यन्ते। कौशाम्बी जनपदस्य कारावासवासिनः बन्दिनः प्रतिसप्ताहं नैकानि आवरकाणि सज्जीकुर्वन्ति। आयान्तु अपरजनसेवार्थं कृतयत्नान् प्रोत्साहयामः। एतत् वास्तविकं सत्कार्यं यत् समाज संवेदनाः शक्ताः करोति। मम प्रियाः देशवासिनः, इदानीं यत् पत्रं मम पुरतः अस्ति तस्मिन् बृहत् चित्रद्वयम् अस्ति। एते चित्रे एकस्य मन्दिरस्य स्तः। प्राक्तनं पश्चात्कालिकं च चित्रे एते वर्तेते। एतयोः चित्रयोः सह यत् पत्रम् अस्ति तस्मिन् एकस्य युवदलस्य विषये कथितम् अस्ति। ये आत्मानं युवा ब्रिगेड् इति युववृन्दं घोषयन्ति।
वस्तुतः अनेन युववृन्देन कर्णाटके श्रीरंगपट्टणम पार्श्वे स्थितस्य श्री वीरभद्रस्वामिनः प्राचीन शिवमन्दिरस्य कायाकल्पः कृतः। मंदिरे सर्वत्र तृणसमूहाः आसन्, तत्र कोऽपि गन्ता एवं वक्तुमपि न शक्नोति यदत्र एकं मन्दिरम् अस्ति। एकस्मिन् दिने कैश्चित् पर्यटकैः अनवधानेन एतस्य उपेक्षितमन्दिरस्य चलचित्रं सामाजिकमाध्यमेषु प्रसारितम्। युववृन्देन यदा एतत् चलचित्रं दृष्टं तदा ते आत्मानम् अवरोद्धुं न शक्तवन्तः। फलतः मन्दिरस्य जीर्णोद्धाराय निर्णयं कृतवन्तः। मन्दिरपरिसरे उत्पन्नानि अतितृणानि कण्टकलताः पादपाञ्च उत्पाटितवन्तः। यत्र पुनर्निर्मितेः आवश्यकता आसीत् तत्र पुनर्निर्माणं कृतम्। तेषां सत्कर्म दृष्ट्वा स्थानीयैः अपि सहयोगः कृतः। केनचित् सिमेंट इति वज्रचूर्णं प्रदत्तं तु केनचित् पेंट इति लेपनवर्णः। एतादृशीभिः विभिन्नाभिः सामग्रीभिः सह जनैः विविध सहयोगः आचरितः। एते युवानः सर्वे विभिन्न कार्यक्षेत्रे सम्पृक्ताः सन्ति। एवं सत्यां व्यस्ततायां सप्ताहान्तिमेषु दिवसेषु समयं निष्कास्य मन्दिरस्य कृते तैः कार्यं कृतम्। मन्दिरस्य द्वारेण सह विद्युत् योजनमपि योऽभिः कारितम्। एवं प्रकारेण एतैः मन्दिरस्य प्राक्तनः वैभवः सुस्थापितः। उन्मादः दृढेच्छाशक्तिश्च सर्वविधलक्ष्यप्राप्तये महत्त्वपूर्णे स्तः। यदाहं भारतस्य यूनः पश्यामि तदा आनन्दितः आश्वस्तश्च अनुभवामि। आनन्दितः आश्वस्तः च एतदर्थं यतो हि मम देशस्य युवजनेषु कैन डू इति कर्णस्य विश्वासः अथ विल डू इति कर्णस्य इच्छा विद्येते। तेभ्यः समाह्वानं नास्ति बृहत्, युवभ्यः किमपि अतिदूरं नास्ति। अहं तमिलनाडोः एकस्य शिक्षकस्य विषये अपठम्। तस्याः नाम हेमलता NK इति। सा विडुपुरम इत्यस्य एकस्मिन् विद्यालये विश्वस्य सर्वप्राचीनां तमिळ भाषां पाठयति। कोविड-19 महामारी अपि तस्याः मार्गम् अवरोद्धुं न शक्तवती। आम्, तस्याः पुरतः समाह्वानम् आसीत्, परं तया नवमार्गः एकः प्रकल्पितः। तया पाठ्यक्रमस्य सर्वेपि 30 पाठाः ध्वन्यङ्किताः। तदाधारेण एनिमेटेड इति अनुप्राणितानि चलच्चित्राणि अपि निर्मितानि। अनन्तरं च पेन ड्राइव इति स्मृतिशलाकया सर्वविद्यार्थिभ्यः चलच्चित्राणि तानि आबण्टितानि। अनेन तस्याः छात्राः सुगमतया पाठान् अवगतवन्तः। अनेन सहैव विद्यार्थिभिः सह दूरवाण्या अपि मध्ये मध्ये संवादं कृतवती। एतेन किल छात्राणाम् अध्ययनं सरलं सुगमं च जातम्। देशे कोरोना संक्रमण काले अध्यापनस्य ये नवप्रकल्पाः निर्मिताः सृष्टाः वा ते अध्ययनार्थम् अस्मिन् काले अमूल्याः सन्ति। अहम् आग्रहं करोमि सर्वशिक्षकान् प्रति यद् अध्ययन सामग्रीम् इमां शिक्षा मन्त्रालयस्य दीक्षा पटले स्थापयन्तु इति। अनेन देशस्य सुदूरवर्ती क्षेत्रवासिनः छात्राः लाभान्विताः भविष्यन्ति। सखायाः इदानीं वार्तां कुर्मः झारखण्डस्य कोरबा जनजातेः हीरामन महोदयस्य। हीरामन महोदय गढ़वाल जनपदस्य सिंजो ग्रामे निवसति। एतद् ज्ञात्वा भवन्तः आश्चर्यम् अनुभविष्यन्ति यत् कोरबा जनजातेः संख्या मात्रं 6,000 वर्तते। एते नगरेभ्यः दूरं पर्वतेषु वनेषु च निवसन्ति। स्वीय समुदायस्य संज्ञार्थं प्रतिष्ठापनायै च हीरामनवर्येण संकल्पितम्। तेन 12 वर्षाणां प्रयासेन परिश्रमेण च प्रायः विलुप्तायाः कोरवा भाषायाः शब्दकोशः निर्मितः। तेन अस्मिन् कोशे गृहसम्बद्ध वस्तूनि आरभ्य दैनिक प्रयोग वस्तूनां कोरवा भाषायां अर्थाः लिखिताः। कोरवा समुदायार्थं हीरामन महोदयेन यत् कृतं तद्देशाय उदाहरणीभूतमस्ति। मम प्रियाः देशवासिनः, एवं कथ्यते यद् अकबरस्य सभायाम् एकः प्रमुख सदस्यः अबुल फजलः आसीत्। असौ एकदा काश्मीर यात्रानन्तरम् अवादीत् यत् काश्मीरे एतादृशं वर्तते यद् अवलोक्य आशु कोपिनः क्रुद्धाश्चापि जनाः उल्लसिताः भवितुम् अर्हन्ति। असौ वस्तुतः काश्मीरस्य केशर क्षेत्राणाम् उल्लेखं करोति स्म। केशरस्तु शताब्दैः काश्मीरेण साकम् एकीभूतः सञ्जातः।
काश्मीरीयः केशरः मुख्यतया पुलवामा, बडगांव, किश्तवाड़ सदृशेषु क्षेत्रेषु उत्पाद्यते। अस्मिन्नेव वर्षे मे मासे काश्मीरीय केशराय जीआई टैग इति भौगोलिकाभिज्ञान सूचकं प्रदत्तमस्ति। एतन्माध्यमेन वयं काश्मीरीय केशरं विश्वविख्यातं कर्तुम् इच्छामः। काश्मीरीयः केशरः वैश्विक स्तरे एतादृक्संभारत्वेन ख्यातः यस्य अनेके औषधीय गुणाः व्याख्यायन्ते। एषः अतीव सुगन्धितः, सुवर्णकः, दीर्घस्थूल तन्तुयुतश्च भवति, येन अस्य चिकित्सकीय उपयोगाः संवर्धिताः भवन्ति। अयं च जम्मू काश्मीरस्य समृद्धस्य सांस्कृतिक दायस्य प्रतिनिधित्वं करोति। गुणवत्तामानकेष्वपि काश्मीरीयः केशरः अद्वितीयः, अन्यदेशीयाभ्यः केशर प्रजातिभ्यश्च विलक्षणः भवति। जीआई टैग इत्यनेन काश्मीरीय केशरः विशिष्टाभिज्ञानेन समीभूतः। जीआई टैग इति प्रमाणीकरणानन्तरं काश्मीरीय केशरः दुबई स्थिते एकस्मिन् महदापणे सूचीबद्धः, येन अस्य निर्यातः समेधिष्यते। अनेन आत्मनिर्भर भारतस्य अस्माकं प्रयासाः सुतरां दृढतराः भवितुम् अर्हन्ति। केशर कृषकाः अपि एतन्निर्णयेन विशेषतः लाभान्विताः भविष्यन्ति। अत्र पुलवामा क्षेत्रे त्रालवासिनः अब्दुल मजीद वान्याः दृष्टान्तमस्ति। असौ हि स्वीयं जीआई टैग युतं केशरं राष्ट्रिय केशराभियानान्तर्गतं पंपोरस्य व्यापार केन्द्रे ई-विपणन माध्यमेन विक्रीणाति। एवमेव अन्येपि जनाः काश्मीरे केशर व्यापारं कुर्वन्ति। आगामिनि क्रमे भवन्तोऽपि यदा केशर क्रयस्य विचारं कुर्वन्तु तदा काश्मीरीय केशरस्य विषये अवश्यं चिन्तयन्तु। काश्मीरीयाणाम् उत्साहमिव तत्रत्यस्य केशरस्य स्वादोऽपि विलक्षणः भवति। मम प्रियाः देशवासिनः, दिनद्वय पूर्वमेव गीता जयन्ती आसीत्। श्रीमद्भगवद्गीता हि अस्माकं जीवनस्य प्रत्येकं सन्दर्भे प्रेरणास्पदी भूतास्ति। अपि भवद्भिः कदाचित् चिन्तितं यत् गीता कथम् अद्भुतग्रन्थत्वेन अभिज्ञायते? प्रथमस्तु एषा भगवतो कृष्णस्य वाणी अस्ति। परं गीताया वैशिष्ट्यम् अस्याः जिज्ञासामूलत्वमपि अस्ति। एषा हि प्रश्नेन आरभते। यदा अर्जुनः भगवन्तं कृष्णं प्रश्नम् अपृच्छत् तदैव संसारः गीताज्ञानम् अवाप्तवान्। गीताम् इव अस्माकं संस्कृतौ यावदपि ज्ञानमस्ति तत्सर्वं जिज्ञासया एव आरभते। वेदान्तस्य तु आरम्भः एव अथातो ब्रह्म जिज्ञासा इत्यनेन सूत्रेण भवति। तदैव अस्माकं संस्कृतौ ब्रह्मणोऽपि अन्वेषणस्य सन्दर्भः विद्यते। एषा हि जिज्ञासायाः शक्तिरस्ति। जिज्ञासा भवन्तं सततं नूतनस्य कृते उत्प्रेरयति। बाल्ये वयम् अधिकं जानीमः, यतो हि तदवस्थायां जिज्ञासा प्रकृष्टा भवति। एतेन स्पष्टं यत् यावत् जिज्ञासा तावदेव जीवनं भवति। यावत् जिज्ञासा तावन् नूतनं ज्ञानार्जनं सम्भवति। अस्मिन् सन्दर्भे अवस्था, परिस्थितिः वा अनर्थकत्वेन परिभाव्यते। जिज्ञासायाः एतादृश्याः एव ऊर्जायाः उदाहरणं मया तमिलनाडोः वृद्धस्य श्रीमतः टी श्रीनिवासाचार्य स्वामिनः च सन्दर्भे ज्ञातम्। श्री टी निवासाचार्यः 92 वर्षीयः अस्ति। अस्याम् अवस्थायामपि असौ सङ्गणकमाध्यमेन पुस्तकं लिखति, तदपि स्वयं टङ्कणं कृत्वा। भवन्तः चिन्त्यमानाः स्युः यत् श्रीनिवासाचार्यस्य समये तु सङ्गणकं प्रचलितम् एव नासीत्। तदा तेन सङ्गणकं कदा अभिज्ञातमिति? एतत् सत्यमस्ति यत् यदा असौ महाविद्यालये आसीत् तदा सङ्गणकं नैव अवर्तत। परं तस्य मनसि जिज्ञासा, आत्मविश्वासश्च युवावस्था सदृशः एव अवर्तत। वस्तुतः श्रीनिवासाचार्य स्वामी संस्कृत तमिल भाषयो विद्वान् अस्ति। तेन अधुनावधि 16मिताः आध्यात्मिक ग्रन्थाः विरचिताः। परं सङ्गणकस्य उद्भवानन्तरं तेन चिन्तितं यदधुना पुस्तकलेखनस्य प्रकाशनस्य च विधयः परिवर्तमानाः सन्ति। तदा तेन 86 वर्षाणाम् अवस्थायां सङ्गणकम् अधीतम्। आत्मनः कृते आवश्यकानां तन्त्रसाधनानां ज्ञानम् अवाप्तम्। साम्प्रतं चासौ स्वीयं पुस्तकं स्वयमेव लिखति।
सखायाः श्रीमतः टी श्रीनिवासाचार्य स्वामिनः जीवनम् एतत् तथ्यस्य प्रत्यक्ष प्रमाणमस्ति यत् जीवनं तावदेव ऊर्जा संपन्नं भवति यावत् जिज्ञासा सप्राणा भवति। ज्ञानस्य वाञ्छा सजीवा वर्तते। अतो अस्माभिः कदापि नैव चिन्तनीयं यद्वयम् अवशिष्टाः असफलाः वा जाताः। अस्माभिः नैव चिन्तनीयं यद्वयं नूतनम् अधिगन्तुम् असमर्थाः अथवा अग्रे गन्तुं न पारयामः इति। मम प्रियः देशवासिनः, सद्यः एव अस्माभिः जिज्ञासया नूतनाधिगमनस्य कार्यसम्पादनस्य च विषये सम्भाषितं। नूतनवर्षे नूतनसङ्कल्पानां चापि विषये चर्चितं। परं केचन जनाः सततं नवचिन्तनं नवकार्यं नूतनसङ्कल्पसिद्धिं चापि कुर्वन्ति। भवद्भिरपि स्वीय जीवने अनुभूतं भवेत् यद् यदा वयं समाजस्य कृते किमपि कुर्मः तर्हि समाजः एव तस्य संवर्धनोर्जां सन्तनोति। सामान्य प्रेरणाभिरपि महनीय कार्याणि सम्पादितानि भवन्ति। एतादृशः एकः युवा श्रीमान् प्रदीप सांगवानः अस्ति। गुरुग्रामस्य प्रदीप सांगवानः 1600 वर्षतः हीलिंग हिमालयाज इत्यभियानं सञ्चालयति। असौ स्वीयवृन्देन स्वयंसेवकैः च साकं हिमालयस्य भिन्नक्षेत्रेषु गच्छति। यत् कृतकापशिष्टं च पर्यटकैः क्षिप्तं भवति तस्य शोधनं करोति। श्री प्रदीपः साम्प्रतं हिमालयस्य भिन्न पर्यटन केन्द्रेभ्यः नैक टनमितं कृतकापशिष्टम् अपाकृतवान्। एवमेव कर्णाटकस्य युव दम्पती अनुदीप मिनूषा इत्येतौ स्तः। ताभ्यां विगते नवंबर मासे एव पाणिग्रहणं कृतम्। विवाहानन्तरं बहवो युवानः पर्यटनाय गच्छन्ति, परम् एताभ्यां दम्पतीभ्यां किमपि विलक्षणम् आचरितम्। एतौ सर्वदा अनुभवतः यज्जनाः स्वीयगृहात् बहिः भ्रमणाय तु गच्छन्ति, परं यत्रापि विरमन्ते तत्र प्रभूतावकरं क्षिप्त्वा प्रत्यागच्छन्ति। कर्णाटकस्य सोमेश्वर समुद्रतटेपि एषैव स्थितिः आसीत्। अनुदीप मिनूषाभ्यां चिन्तितं यदेतौ सोमेश्वर समुद्रतटे जनैः यदा अपशिष्टं क्षिप्तं तस्य शोधनं करिष्यतः। नवदम्पतीभ्यां स्वीय विवाहानन्तरम् एषः एव सङ्कल्पः सर्वप्रथमं सन्धारितः। द्वाभ्यामेव स्वीय प्रयासैः समुद्रतटस्य प्रभूतावकरः अपाकृतः। एतत् सङ्कल्प विषये अनुदीपः स्वीय सामाजिक माध्यम संकेतेनापि सूचितवान्। तस्य गौरवास्पदं विचारेण प्रभाविताः अनेके युवजनाः ताभ्यां साकम् आगताः। भवन्तः एतत् ज्ञात्वा आश्चर्यान्विताः भविष्यन्ति यदेतैः सम्भूय सोमेश्वर समुद्रतटात् 800 किलोमीटरः अपशिष्टः अपाकृतः। सखायाः सत्सु एतेषु प्रयासेषु अस्माभिः इदमपि विचारणीयं यत् अयम् अवकरः एषु समुद्रतटेषु पर्वतेषु च केन प्रकारेण सञ्चितो भवति। अन्ततस्तु अस्मासु एव कश्चन अवकरमिमं तत्र त्यक्त्वा प्रत्यागच्छति। अस्माभिः प्रदीप अनुदीप मिनूषा सदृशान् एव स्वच्छताभियानं प्रवर्तनीयं। परं च एतस्मादपि प्राक् अस्माभिः इदमपि सङ्कल्पनीयं यद्वयम् अवकरं मनागपि नैव वितानि करिष्यामः। परमार्थेन तु स्वच्छ भारताभियानस्यापि प्रथमोऽयं सङ्कल्पः। एवम् एकम् अपरं वृत्तम् अहं भवतः स्मारयितुं वाञ्छामि। कोरोना कारणात् वर्षेऽस्मिन् एतद् विषयिणी चर्चा तावती नैव सञ्जाता। अस्माभिः देशोऽयम् एकलप्रयुक्तकृतकात् मुक्तः नूनं करणीयः। अयमपि 2120 वर्षस्य सङ्कल्पेषु अन्यतमः अस्ति। अन्ते चाहं नूतन वर्षार्थं भूयसीः शुभकामनाः वदामि। भवन्तः स्वयं स्वस्थाः भवन्तु, स्वीय कुटुम्बम् अपि स्वस्थं सन्धारयन्तु। आगामिनि वर्षे जान्युआरी मासे अभिनवान् विषयान् अवलम्ब्य मनोगतं भविता। भूयो भूयः धन्यवादाः।